द्वादश गण परमेशिदाय शुक्ल ध्यानाय पवित्राय सर्वज्ञाय स्वयंभुवि सिद्धाय विद्याय परमात्मने परम सुखाय त्रिलोकमयी व्याप्ताय अनंत संसार चित परिमर्दनाय अनंत ज्ञानाय अनंत दर्शनाय अनंत सुखाय अनंत वीराय त्रिलोक मंशकराय सत्य ज्ञानाय सत्य ब्राह्मणी धनेन्द्र फणा मंडल मंडिताय ऋषि आरिका शावक शाविका प्रमुख चतुर्संग उपसर्ग विनाशनाय घाती कर्म विनाशनाय अघाती कर्म विनाशनाय अवपादम अस्माकं श्री श्री श्रीमान श्रेयांश जी जी अरविंद जी ग्रेटर नोएडा निवासनाय सपरिवार श्रेष्ठ श्रीमान दीपक जी पूजा जी के स्वास्थ्य लाभ हेतु श्रेष्ठ श्रीमान जय कुमार जी प्रतीक जी राहुल जी सपरिवार गाजियाबाद निवासनाय सपरिवार श्रेष्ठ श्रीमान गौरव जी रजनी जी मीरू जी सपरिवार श्रेष्ठ श्रीमान रविकांत जी सविता जी एवं समस्त संस्थानों वैदानम संयुक्त परिवार से एवं समस्त ज्ञानदानम गुरुकुल के छात्र छात्रा सपरिवार से एवं समस्त औषधि दानम मरीज के शीघ्र स्वास्थ्य लाभ हेतु एवं आरोग्यार्थम च एवं अरिष्ट निवारणार्थम मृत्युम गति कामम बलि कामम क्रोधम पापम वैरम सभयम सअग्निभयम सराज्यभयम सदुष्टभयम सचोरभयम समृगभयम सपरमंत्रम सशूलरोगम सक्षयरोगम सकुष्ठरोगम सर्वनरमार्यम सगजमार्यम सकुलरोगम सर्वअशुमार्यम सर्महिषमार्यम सवृक्षमार्यम सगुणमार्यम सपत्तमार्यम सपुष्पमार्यम सफलमार्यम सर्वेतालमार्यम सराष्ट्रमार्यम सदेशमार्यम सर्विश्वयानी सर्शाकनी डाकनी भयानी सर्वेदनियम सर्वोहनियम सर्वकर्माष्टिकम। ओम सुदर्शन महाराज मम चिक विक्रम सत्य तेजो बल शौर्यवीर शांति पूरे पूरे सब जीवानंदनम सब जनानंदनम सब भव्यानंदनम सब गोकुलानंदनम सब ग्रामानंदनम सब नगरानंदनम सब खेटानंदनम सब कर्वटानंदनम सब पत्तानंदनम सब दोमुखानंदनम सब शंभानंदनम सब लोकानंदनम सब देशानंदनम सब यजमानंदनम सर्वं दुःखं हन दह दह पच पच कुट कुट शीघ्रं शीघ्रं यत् शुभं त्रिलोकेषु व्याधिवेशं वर्जितम् अभितक्षयम् आरोग्यं स्वस्तिरस्तु विदेति शमस्तु। कुल भक्त धन्य धन सदास्तु चंद्रपुर बांसपुर मल्लीवन बल्लू बलराम पुष्पगंज शीतलनाथ मुनिशुभर नेमिनाथ पारसनाथ इत्यादि नमः। श्री शांतिरस्तु शमस्तु जयमस्तु नित्यमारोग्यमस्तु सतपुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु अभिवृद्धिरस्तु। कुल भक्त धन्य धन श्री सतम बल आरोग्य ऐश्वर्य प्रगतिरस्तु। ओम नमः भगवते संपूर्ण कल्याण मंगल मोक्ष पुरुषार्थ भवतु। ओम नमः भगवते।